శ్రీమాత్రే నమః. భజే శ్రీచక్రమధ్యస్థాం దక్షిణోత్తరయోः సదా శ్యామా వార్తాళి సంసేవ్యాం భవానీం లలితాంబికాం. దేవ్యా నిధిః పతిస్త్వాస్తే స్వగణైః పరివేష్టితః వారుణేతు మహాకోణే మదనో రతిసంయుతః. పాశాంకుశధనుర్బాణధరో నిత్యం విరాజతే శృంగారామూర్తిమంతస్తు తత్ర సన్నిహితాః సదా. ఈశానకోణే విఘ్నేశో నిత్యం పుష్టిసమన్వితః పాశాంకుశధరో వీరో విఘ్నహర్తా విరాజతే. విభూతయో గణేశస్య యాయా సంతి నృపోత్తమా తా సర్వా నివసంచత్ర మహైశ్వర్యసమన్వితాః. प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समष्टयः एते ब्रह्मादयः प्रोक्ता सेवन्ते जगदीश्वरीम्. महामारकतस्याग्रे शतयोजनदैर्घ्यवान् प्रवाळसालोऽस्य परः कुङ्कुमारुणविग्रहः. मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानां स्वामिनः पञ्च सन्ति च. हृल्लेखा गगनरक्ता चतुर्थी तु कराळिका महोच्छुष्मा पञ्चमी च पञ्चभूतसमप्रभाः. पाशाङ्कुशवराभीति धारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः. प्रवाळसालादग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महासालोऽस्ति भूमिपा. तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयान्येव तटाकाश्च सरांसि च. श्रीदेव्या एव तारास्युस्ते तत्र निवसन्ति महाविद्या महाभेदा सन्ति तत्रैव भूमिपा. निजावरणदेवीभिर्निजभूषणवाहनैः तत्र चाम्नाय देवीनां सदनानि बहून्यपि. तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयान्येव तटाकाश्च सरांसि च. श्रीदेव्या एव तारास्युस्ते तत्र निवसन्ति महाविद्या महाभेदा सन्ति तत्रैव भूमिपा. निजावरणदेवीभिर्निजभूषणवाहनैः. इति श्रीदेवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां द्वादशस्कन्धे एकादशोऽध्यायः. अथ द्वादशोऽध्यायः. मणिद्वीपनिरूपिणे भुवनेश्वरी माहात्म्यं. व्यास उवाच. तदेव देवी सदनं मध्यभागे विराजते सहस्रस्तम्भसंयुक्ताः चत्वारस्तेषु मण्डपाः. शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः. एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः. कोटिसूर्यसमाः काञ्च भ्राजन्ते मण्डपाः शुभाः तन्मण्डपानां परितः काश्मीरवनिका स्मृता. मल्लिका कुन्दवनिका यत्र पुष्कलकाः स्थिताः असङ्ख्याता मृगमदैः पूरितास्तत्सवान् नृपा. महापद्माटवी तद्वत् रत्नसोपाननिर्मिता सुधारसेन सम्पूर्णा गुञ्जन्मत्तमधुव्रता. हंसकारण्डवाकीर्णा गन्धपूरितदिक्तटा वनिकानां सुगन्धैस्तु मणिद्वीपं सुवासितम्. शृङ्गारमण्डपे देव्यो गायन्ति विविधैः स्वरैः
सभासदो देववर मध्ये श्रीजगदम्बिका मुक्तिमण्डपमध्ये तु मोचयत्यन्निशं शिवा ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे चतुर्थमण्डपे चैव जगद्रक्षाविचिन्तनं मन्त्रिणी सहिता नित्यं करोति जगदम्बिका। श्रीमात्रे नमः। हरिः ओं तत्सत्।